योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। दादाघ्वदाप् दादाघ्वदाप् सूत्रे दारूपाणां धारूपाणां च संज्ञा भवति इति यदि अर्थः स्वीक्रियते तर्हि दोषः भवति इति दोषाशङ्कनार्थं अत्र वार्तिकमारब्धं समानशब्दप्रतिषेधः वक्तव्यः भवति। समान शब्द से प्रतिषेधो न वक्तव्य अर्थवतः ग्रहण क्रियते अनर्थक प्रतिषेधः अप्रतिषेधः इत्युक्तम्। अनर्थकः प्रतिषेधः इत्युक्ते अर्थवद्ग्रहणात् अनर्थकः प्रयोजनाभाववान् प्रतिषेधः अतः प्रतिषेधः न वक्तव्यः इति उत्तरे उक्ते ततः परं पुनः संज्ञा अनुपसर्गाद्वा इति। अत्र पूर्वं पृष्टं किं समानशब्दात् प्रतिषेधः इत्यत्र उदाहरणं किं पृष्टं प्रणिधारयति प्रणिधारयति इत्यत्र गुसंज्ञा प्राप्नोति इति पृष्टं। तत्र दार् इत्यस्यैव अर्थवत्वमस्ति दा इत्यस्य अर्थवत्वं नास्ति इत्युत्तरम् उक्त्वापि अग्रिमवार्तिक अवतरणार्थम् अस्माभिः सम्यक् एतद् अवगन्तव्यं। वार्तिककारस्य यद् वार्तिकम् उत्तरत्र वर्तते तस्य वार्तिकस्य अवतरणम् इत्युक्ते आरम्भः भवेदित्युक्ते कस्यचित् वार्तिकस्य आरम्भः भवेदित्युक्ते तत्र काचित् पूर्वपीठिका अपेक्षिता भवति। तत् पूर्वपीठिका स्थापनार्थत्वेन भाष्यकारः एकं वार्तिकं लिखितवान् अनुपसर्गाद्वा इति। अनुपसर्गाद्वा इति एतद्वार्तिकं भाष्यवार्तिकं न तु वार्तिककारस्य वार्तिकम्। अतः भवताम् अवगमनसौकर्याय अत्र पुष्पे व्यत्यासः अस्ति, पश्यन्तु। अनुपसर्गाद्वा इत्यत्र पुष्पचिह्नं व्यतिरिक्तं समानशब्दप्रतिषेधः इत्यत्र पुष्पचिह्नं व्यतिरिक्तं। तस्मात् एतद्भाष्यं तावत् भाष्यवार्तिकम्। अतः पश्यन्तु समाधानहेत्वन्तरभाष्यवार्तिकम् इति उपरि लिखितमस्ति। अत्र चेत् एतावदेव लिख्यते आक्षेपवार्तिकं वार्तिकम् इति एतावदेव लिख्यते चेत् तद् वार्तिककारस्यैव वार्तिकम् अर्थात् कात्यायनस्य वार्तिकम् इत्यर्थः। एवं चिह्नितमस्ति अथवा उपरि भाष्यवार्तिकम् इति लिख्यते चेत् तद् भाष्यकारस्य वार्तिकम् इत्यवगन्तव्यम्। तद् वार्तिकं किमर्थं लिख्यमानम् इत्युक्ते उत्तरत्र एतद् वार्तिककारस्य वार्तिकमेकमस्ति नवार्थवतो ह्यागमस्तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथान्यत्र इति एकं वार्तिकमस्ति। तस्य अवतरणार्थं किमपि अपेक्षितं। तस्य अवतरणार्थम् आरम्भार्थं किञ्चित् अपेक्षितं तदर्थं विप्रतिषेधाद्वा इत्युक्तं। क्षन्तव्यः विप्रतिषेधाद्ना किम् अनुपसर्गाद्वा इत्युक्तं। ततः परं यद्येवं तर्हि इहापि न प्राप्नोति इति अस्य वार्तिकस्य उत्पत्तौ किञ्चित् बीजमारभ्यते, पूर्वपक्षः आरभ्यते। तस्य उत्तरत्वेन एतद् वार्तिकमस्ति। तर्हि पूर्वपक्षार्थम् अनुपसर्गाद्वा इति वार्तिकं भाष्यकारेण लिखितम्। अस्तु, अनुपसर्गाद्वा इति यदा उक्तं तदानीं दार् इत्येतं प्रत्येव प्रनि इत्यनयोरुपसर्गत्वं दा इत्येतत् प्रति तु प्रनि इत्यनयोरुपसर्गत्वमेव नास्ति, तस्मादत्र क्लेशो नास्ति इति यदि उच्यते तर्हि प्रनिदापयति इत्यत्रापि क्लेशो भवति इति प्रश्नः पृष्टः। कथं? दाधातोः ण्यन्तात् दाधातोः निच् प्रत्ययः निच् प्रत्ययं कुर्मश्चेत् अर्तिह्रीविलीक्नुयि क्ष्माय्यातां पुङ्गणौ इत्यनेन कश्चिदागमः भवति पुगागमाख्यः। तर्हि पुगागमे कृते किं जायते? पुकितु दाप् इति भवति। आद्यन्तौ टकितौ इति किञ्चित् सूत्रमस्ति। कित्वात् सः अन्तावयवः सम्पद्यते, अतः दाप् इति इदानीं धातुभागः। धातुभागः कः? दाप् इति धातुभागः। तस्य अग्रे निच् वर्तते। तर्हि प्रनिदापयति इति रूपणसिद्धिकरणसन्दर्भे दा इत्यस्य अर्थवत्वमस्ति वा? दा इत्यस्य अर्थवत्वं नास्ति। किमर्थम्? आगमविशिष्टस्यैव यथा पूर्वं दार् इत्यस्य अर्थवत्वं तद्वदत्रापि दाप् इत्यस्य अर्थवत्वं, केवल दा इत्यस्य अर्थवत्वं नास्ति। अतः दाप् इति अर्थवान्, अतः केवलं दा इति अर्थवान् नास्ति, तस्माद्धेतोः घुसंज्ञापि अत्र न प्राप्नोति इति प्रथमपक्षेन प्रश्नः। द्वितीयपक्षेन कः प्रश्नः? अनुपसर्गाद्वा इति वार्तिकानुरोधेन अत्र कः प्रश्नः इति चेत् भोः दा इत्येतं निमित्तीकृत्य अत्र प्रनि इत्येतौ न स्थः,
तर्हि कथं दापं निमित्तीकृत्य तर्हि एतयोरुपसर्गत्वं किं निरूपितं दाप निरूपितम् अतः दापं प्रति एतौ उपसर्गौ केवल दा इत्यस्य कृते एतयोरुपसर्गत्वं भवितुं नार्हति किमर्थं यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञकाः भवन्ति अत्र दापि इत्यनेन या क्रिया उक्ता तत्क्रियायुक्ताः एव एते प्रादयः तं प्रत्येव दापि इत्येवं प्रत्येव उपसर्गाः भवन्ति न तु केवलं दा इत्यस्य कृते तस्मात् दानिरूपित उपसर्गत्वं प्राणी इत्यनयोर्नास्ति अतः किं न प्राप्नोति प्रणिदापयति इत्यत्रापि णत्वं न प्राप्नोति इति प्रश्नः पृष्टः यद्देवं ह्यापि तर्हि न प्राप्नोति प्रणिदापयति प्रणिधापयति इति अत्रापि नेतौ दाधावर्तवन्तौ नाप्येतौ दाधो प्रतिक्रियायोगः इति पृष्टम् एतावत् अस्माभिः पूर्वमेव अधीतम् इत ऊर्ध्वं नवार्थवतो ह्यागमस्तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथान्यत्र इति मया पूर्वमेव उक्तमस्ति परिभाषेन्दुशेखरे एषा एका परिभाषात्वेन निविष्टा अस्ति यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति रूपेण इति सा परिभाषा या अस्ति सा एतन्मूलिका एव तर्हि यदागमः यमुद्दिश्य आगमः विहितः सः यदागमः यमुद्दिश्य आगमः यदागमः अत्र मध्यमपदलोपि समासः यस्य आगमः यदागमः इति न यमुद्दिश्य विहितः आगमः सः यदागमः यदागमः तद्गुणीभूतः यमुद्दिश्य अयं विहितः तद्गुणीभूतः तद्गुणीभूतः इत्युक्ते शास्त्रेण तदवयवत्वेन बोधितः दा इत्यस्य अवयवः सन् पकारः तद्ग्रहणेन दाग्रहणेन गृह्यते तस्मात् दा इस् इक्वल् टु दाप् इति जातम् इदानीं किं जातं दा इस् इक्वल् टु दाप् इति जातं तर्हि दा इत्येतं प्रति उपसर्गत्वमस्ति वा न वा इति द्रष्टव्यं चेत् दाप् इत्येतं प्रति उपसर्गः अस्ति चेत् अलप् दाप् इत्येतं प्रति उपसर्गता अस्ति चेदपि दा इत्येतं प्रत्यपि उपसर्गत्वं भवति कुतः भवति इत्युक्ते दाप् दा इत्यनयोर्मध्ये कोऽपि भेदो नास्ति कुतः नास्ति यदागमः यमुद्दिश्य आगमः विहितः कमुद्दिश्य विहितः दा इति धातुमुद्दिश्य विहितः आगमः कः आगमः पुक् इति आगमः सः तद्गुणीभूतः दा इत्यस्य अवयवभूतः गुणशब्दः अवयववाचकः अत्र तद्गुणीभूतः दा इत्यस्य अवयवत्वेन गृहीतः तद्ग्रहणेन दा इत्येतद्ग्रहणेन गृह्यते तस्मात् दा इस् इक्वल् टु दाप् अवगतं वा तर्हि दा इस् इक्वल् टु दाप् भवति चेदपि दा रूपं तु नास्ति खलु तत्र दाप् रूपमस्ति खलु इति प्रश्नः उदेति दादाघ्वदापिति सूत्रे दाप् इत्यस्य कृते घुसंज्ञा न विहिता दा इत्यस्य कृते एव विहिता तर्हि दा इत्यस्य कृते विधीयमाना घुसंज्ञा कथं दाप् इत्यस्य भवितुमर्हति स्वरूपे किञ्चित् भेदः अस्ति खलु इति प्रश्ने तत्र तद्धर्मः आरोप्यते इत्यर्थः तर्हि दाप् इत्युक्ते दा एव अन्यः भवितुं नार्हति दा इत्यस्मिन् यच्च यावच्च कार्यं तत्सर्वं कार्यं दापेरपि भवति इत्यर्थः तर्हि दा इत्यस्य किं कार्यं घुसंज्ञां निमित्तीकृत्य णत्वमिति कार्यं तत् दापेरपि भवति तस्मात् प्रणिदापयति प्रणिधापयति इत्यत्र न कोऽपि दोषः अस्ति तस्मात् णत्वं सिद्ध्यति इत्युक्तम् भोः तर्हि उरण्ड्रपरः इत्यनेन रेफः कश्चित् आगमः खलु विधीयते दृधातोः णिचि वृद्धिर्भवति चेत् आर् इति वृद्धिर्भवति आर् इति वृद्धिकरणसन्दर्भे आकारस्य कृते अयं रेफः आगमः खलु विधीयते तर्हि यदागमः तद्गुणीभूतः तद्ग्रहणेन गृह्यते तर्हि दार् इत्यपि दाग्रहणेनैव गृह्येत खलु इति पुनः प्रश्नः दार् इत्यपि दाग्रहणेन गृहीतुं शक्यते खलु इति प्रश्ने तथा न भोः यमुद्दिश्य आगमः विहितः इति अपेक्षितं कस्य कृते अयं रेफः आगमः आकारस्य कृते रेफः आगमः आकाररूपा वृद्धिः रपरासं प्रवर्तते तर्हि रेफः कस्य आगमः आकारस्य आगमः दकारस्य आगमो नास्ति अतः तत्र यदागमपरिभाषा प्रवर्तनं नार्हति
तर्हि प्रणिधारयति इत्यत्र यदागमपरिभाषा अत्र न प्रवर्तते, प्रणिदापयति इत्यत्र तावत् यदागमपरिभाषा प्रवर्तते, तस्मात् दोषः नास्ति। अतः समानशब्दप्रतिषेधः न वक्तव्यः इति सिद्धम्। अवगतं वा? समानशब्दप्रतिषेधः किमर्थं वक्तव्यः? प्रणिधारयति प्रणिधारयति इत्येतदर्थः इत्युक्तं तत्र उत्तरद्वयमुक्तम् अर्थवद्ग्रहणेन इष्टसिद्धिर्भवति अथवा अनुपसर्गाद्वा इष्टसिद्धिर्भवति इति उत्तरद्वयमुक्तमासीत्। तदुत्तरस्य उपरि पुनः प्रश्नः पृष्टः, यदि अनुपसर्गाद्वा इति उच्यते अथवा अर्थवद्ग्रहणमिति वा उच्यते तर्हि प्रणिदापयति इत्यत्र यत्र अपेक्षितं तत्रापि णत्वं न प्राप्नोति कुसंज्ञायाः अभावादिति प्रश्नः पृष्टः। तस्य उत्तरं यदागमपरिभाषया दत्तम्। इतः परम् अग्रे विचारः आरभ्यते, यदागमपरिभाषायाः सत्त्वे दोषाः सन्ति वा न वा, क्लेशः कोऽपि अस्ति वा न वा इति अग्रे यदागमपरिभाषाविषये चिन्त्यते। समानशब्दप्रतिषेधः वक्तव्यो वा न वा इति विषये तु विचारः समाप्यते। अस्तु, न वा अर्थवतो ह्यागमस्तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथान्यत्र न वा एष दोषः। अर्थवतः आगमस्तद्गुणीभूतः अर्थवद्ग्रहणेन गृह्यते। अर्थवतः एव आगमः विधीयमानः। आकारस्य यः रेफरूप आगमः सः अर्थवान् नास्ति, आकारः अर्थवान् नास्ति, दृ इति अर्थवान्, तर्हि दा इत्येव अर्थवान् भवितुमर्हति। अतः तत्र एकं स्पेशल पदमस्ति अर्थवतः आगमः। अर्थवतः आगमस्तद्गुणीभूतः अर्थवद्ग्रहणेन गृह्यते यथा अन्यत्र। अन्यत्रापि एवं दृष्टम्। अन्यत्र किं दृष्टम्? अर्थवतः आगमः अर्थवद्ग्रहणेन गृह्यते इति अन्यत्र दृष्टम्। क्वान्यत्र लविता चिकीर्षिते चिकीर्षिता इति। किं कृतमत्र? लविता इत्यत्र लूञ् पवनकरणयोः इति धातोः तृच् इति प्रत्ययः कृतः। तृच् प्रत्ययं कृत्वा ततः परं किं कृतम्? आर्धधातुकस्य ड्बलादेः इत्यनेन इडागमः कृतः। लू इता इति जातम्। लू तृ इति आसीत्, तृ इति तृचः इडागमः कृतः, लू इतृ इति जातम्। लू इतृ इत्यवस्थायां सार्वधातुकार्धधातुकयोः इति गुणः कर्तव्यः। लो इतृ एचोयवायावः अवादेशः लवितृ लविता इति प्रथमा एकवचनम्। अत्र यथा लूञ् धातोः तृच् प्रत्यये तृ इत्यस्य आर्धधातुकत्वम् इति यः धर्मः इडागमात् प्रागासीत् सः इडागमानन्तरमपि गृह्यते। तर्हि तृ इत्यागमानन्तरं तृ इत्यस्य इडित्यागमानन्तरम् इतृ इत्यस्य आर्धधातुकत्वेन व्यवहारः अन्यत्रापि कृतः अस्ति। अन्यथा लु इ तृ इति वर्तते, मध्ये इटा व्यवधानमस्ति इति कृत्वा गुणः एव न स्यादिति दोषः। मध्ये व्यवधानं भवति चेत् गुणः न भवितुमर्हति, तर्हि गुणः न स्यादिति दोषः उत्पद्यते। अतः किं कृतं? तत्र इतृ इति आगमः आर्धधातुकः इति स्वीकृतम्। इत्यागमविशिष्टः तृच् आर्धधातुकः इति स्वीकृतं। तद्वदत्रापि सिद्ध्यति। दाप् इत्येव धातुः, दाप् इति धातुः दा इत्यनेन गृह्यते। एवं चिकीर्षति इत्यत्रापि कृ धातोः सनि सनः इडागमः कृतः अस्ति, सन्त्वेन सह गृह्यते। सन्त्वेन इट् सहितः गृह्यते, अत एव संज्ञोः इति द्वित्वादिकार्याणि भवन्ति इति। लौकिकमेकम् उदाहरणं वक्तव्यं चेत् देवदत्तः जातः। देवदत्तस्य जननकाले मुखे दन्ताः नासन्, सत्यं वा? शिरसि तावन्तः केशाः अपि नासन्। किञ्चित् कालानन्तरं वयसि वृद्धे तस्य दन्ताः आगताः, केशाश्च सम्यक् आगताः। इदानीं सः देवदत्तः न इति वक्तुं शक्यते वा? जननकाले अन्यः आसीत्, इदानीम् अन्यः इति न व्यवह्रियते। अथवा कस्यचित् उत्पत्तिकाले अङ्गुलिपञ्चकम् आसीत्, किञ्चित् दिनानन्तरं षष्ठी एका अङ्गुलि रत्रपार्श्वे कुत्रचित् आगतः, तदानीं किम् अयं देवदत्तो न इति व्यवहर्तुं शक्यते? न, सः देवदत्त एव भवति। तस्मात् अङ्गाधिक्ये सति अन्यत्वव्यपदेशः लोके न दृष्टः। अङ्गाधिक्ये सति अन्यत्वव्यपदेशः लोके न दृष्टः। तद्वदत्रापि किञ्चिदङ्गं वर्धते चेत् तद्ग्रहणेन ग्रहणं कृत्वा तत्त्वव्यपदेशः न विहन्यते इति लोकन्यायसिद्धा एषा परिभाषा भाष्यकारेण अत्र उक्ता। अत्र एतत् सर्वम् अत्र कैयटेन स्पष्टम् उल्लिखितमस्ति, भवन्तः अत्र द्रष्टुमर्हन्ति।
अत्र अस्ति देवदत्तस्य अंगाधिक्येपि इति किञ्चिदेकं वाक्यं भवति, अतः तत् किञ्चित् अनन्तरं द्रष्टुमर्हन्ति। अत्र पुनः प्रश्नः पृच्छ्यते। कः प्रश्नः? भवता भोः किमुक्तम् आगमः तद्ग्रहणेन गृह्यते इत्युक्तम्। अस्तु, आगमः क्रियताम्, आगमः क्रियते चेत् शब्दनित्यत्वं सिद्ध्यति वा इति प्रश्नः। पष्पशान्निके, पष्पशान्निकं नाम प्रथममान्निकं, तस्मिन् आन्निके किं लिखितं भाष्यकारेण वार्तिककारेणापि? सिद्धे शब्दार्थसंबंधे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः यथा लौकिकवैदिकेषु इति किञ्चित् लिखितम्। तत्र सिद्धे शब्दार्थसंबन्धे इति कथनकाले सिद्धशब्दः नित्यपर्यायः इत्युक्तम्। सिद्धमित्युक्ते अत्यन्तसिद्धः, साध्यो नास्ति। साध्यमित्युक्ते यदेतावता उत्पन्नं नास्ति तत् साध्यं भवति। सिद्धमित्युक्ते यदेतावता रेडी अस्ति। रेडी इत्यनेन नित्यः इत्यर्थः सिद्धशब्दस्य इति व्याख्यानं कृतम्। तर्हि नित्यः इत्यस्य कः अर्थः भोः इति पृष्टे, नित्यशब्दस्य कूटस्थैः अविचालिभिः अनपायोपजनविकारिभिः भवितव्यं तद् नित्यमिति कथ्यते। यत्कूटस्थम् अविचालि अनपायोपजनविकारी तन्नित्यं तत्सिद्धम् इति एवं रूपेण व्याख्यानं कृतं तत्र। तर्हि कूटवत् तिष्ठन्ति इति कूटस्थाः। कूटस्थाः इत्युक्ते शिलायाः एकं पात्रं भवति, तत्र तण्डुलादिकं धान्यादिकं संस्थाप्य मुसलेन अवहननं कृत्वा तस्य पौडर् चूर्णं निर्मीयते पूर्वकाले। इदानीं तु मिल् सर्वमस्ति, तदर्थं किम् आट्टा चौकी इति सर्वं वदन्ति, तदस्ति इदानीं तु। पूर्वकाले तु तथा नासीत्। पूर्वकाले तु शिलायाः एकरन्ध्रयुतं पात्रं भवति स्म, तद् भूमौ स्थापितं भवति स्म। तत्र इदं सर्वं धान्यादिकं संस्थाप्य मुसलेन अवहननं कुर्वन्तः धान्यं चूर्णीकुर्वन्ति स्म। तत्र चूर्णीकरणकाले यत् कूटवत् तिष्ठति, कूटवत् तिष्ठति इत्युक्ते यत् स्थिरं तिष्ठति। अन्तः स्थापितानि धान्यानि तु चूर्णानि भवन्ति, परन्तु कूटं कदापि न गच्छति। कियद्वा ताड्यतां कूटं तथैव खलु भवति। तर्हि कूटवद् यः तिष्ठति, तर्हि कूटवद् इत्युक्ते अचलः स्थिरः यः तिष्ठति सः नित्यः इत्यनेन कथ्यते। यस्य अभिवृद्धिर्वा नाशो वा न भवति सः नित्यः इति कथ्यते। आगमः इत्युक्ते कः? यः पूर्वं नासीत् नूतनतया तत्र उत्पद्यमानः। तर्हि आगमः भवति चेत् अभिवृद्धिर्जाता, अङ्ग उपचयः जातः। तर्हि उपचयः जातः यदि, तर्हि तत् नित्यमित्यनेन कथयितुं शक्यते वा इति प्रश्नः। शब्दानां नित्यत्ववादिनः भवन्तः वैयाकरणाः आगमं कञ्चित् वदन्ति चेत् तत्र वर्ण उपचयः जायते। वर्णोपचये जाते भवतां शब्दनित्यत्वम् इति यः वादः सः तिष्ठति किम् इति प्रश्नः। पश्यन्तु, युक्तं पुनर्नियन्नित्येषु नाम शब्देष्वागमशासनं स्यात्। किं नित्यं किम्? आगमशासनं नित्यशब्देषु किं भवितुमर्हति इति प्रश्नः। न भवितुमर्हति। कुतः? नित्येषु नाम शब्देषु कूटस्थैरविचालिभिर्वर्णैः भवितव्यम् अनपायोपजनविकारिभिः। अनपायः इत्युक्ते अपायः नाशः, अनपायः इत्युक्ते नाशस्य अभावः, उपचयः इति वृद्धिः, आधिक्यं तस्य अभावः अनुपचयः, विकारः इत्युक्ते कीशदिव व्यत्यासः, तत्सर्वं यत्र न भवति तस्य कृते वदामः नित्यमिति। परन्तु आगमश्च नाम अपूर्वः शब्दः उपजनः। तर्हि नूतनतया किञ्चित् तत्र उत्पद्यते, तर्हि कथं भवता नित्यत्वं साधयितुं शक्यते शब्दस्य? तर्हि शब्दनित्यत्वं विहन्यते खलु इति प्रश्नः पृष्टः। यदि भवता यदागमपरिभाषा समाप्ता अत्र आगमः स्वीक्रियते चेत् शब्दशास्त्रे नित्यत्वहानिरूपदोषं मनसि निधाय तदत्र आरब्धम्। उत्तरं वदति। अथ युक्तं यन्नित्येषु शब्देषु आदेशाः स्युः। प्रत्याक्षेपरूपेण उत्तरं वदति। प्रत्याक्षेपरूपेण भोः सः पृष्टवान्, यदि आगमः क्रियते तर्हि शब्द उपचयः जायते, वर्ण उपचयः जायते, नित्यत्वं हन्यते इति। भोः आदेशः भवति चेत् नित्यत्वं न विहन्यते वा इति पृच्छति।
कुतः आदेशः इत्युक्तेपि अन्यं कञ्चित् निष्कास्य अयं नूतनतया तत्र खलु उपतिष्ठते सुधी उपास्य इत्यत्र ईकारं ततः अपसार्य यकारः खलु आयाति तर्हि अत्रापि तु विकारः जायमानः एव तर्हि अत्र कथं भवता नित्यत्वं वक्तुं शक्यते यदि आगमे उपचयः भवति इत्यतः नित्यत्वं न भवति इति कथयति तर्हि आदेशेषु कथं नित्यत्वं वक्तुं शक्नोति इति पृष्टम् अथ युक्तं यन्नित्येषु शब्देष्वादेशाः स्युः आदेशाः भवितुमर्हन्ति वा यदि आदेशाः अपि न भवन्ति तर्हि भवता एतावत् बृहत् शास्त्रं किमर्थं सर्वे आदेशाः एव खलु अधिकतया अत्र विधीयन्ते रामः इत्यत्र रामसु इत्यवस्थायां सकारस्य यशसो रुः इत्यनेन रु इत्यादेशः भवति रु इत्यस्य विसर्ग आदेशः भवति तर्हि आदेशः भवति चेत् भवता शब्दनित्यत्वं तिष्ठति वा इति पृष्टे तत्र नूतनमेकम् उत्तरमुक्तं बाढं युक्तं शब्दान्तरैरिह भवितव्यं तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिर्युक्ता इति बाढं युक्तम् इत्युक्ते सत्यं युक्तमेव युक्ततरमेतत् कुतः भवान् यथा चिन्तयति तथा अस्माभिर्नैव क्रियते सुधी उपास्य इति आसीत् तत्र इकारं निष्कास्य तस्य स्थाने यकारः आगच्छति इति बालबोधाय एवं न क्रियते सुधी उपास्य इति भिन्न एव शब्दः अस्ति शुद्ध्युपास्य इति अपर एव शब्दः अस्ति शब्दान्तरैरिह भवितव्यं सुधी उपास्य इति प्रयोक्तव्ये शुद्ध्युपास्य इति साधुर्भवति इति अस्माभिरुच्यते किमुच्यते सुधी उपास्य इत्यत्र सुधी इत्यत्र इकारबुद्धिप्रसंगे यकारबुद्धिः साध्वी भवति इति बुद्धिविपरिणामः अस्माभिरुच्यते अतः आदेशाः यत्र भवन्ति तत्र पूर्वमेकमासीत् इदानीम् अन्यद्भवति इति नाशयः एतद्बुद्धिः पूर्वमासीत् इदानीम् एषा बुद्धिः क्रियते इति केवलम् अतः अत्र लिखति पश्यतु शब्दान्तरैरिह भवितव्यं तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिर्युक्ता अन्यस्य शब्दस्य प्रसंगवेलायां शब्दान्तरस्य प्रसक्तिस्तत्र उच्यते अतः षष्ठीस्थाने योगा इत्यत्र कौमुद्यां लिखति आचार्यः स्थानञ्च प्रसङ्गः इति प्रसङ्गः इत्यस्य प्रसक्तिः संभावना मात्रं यद्यत्र इकारः स्यात् तर्हि यकाररूपेण परिणम्येत इति रूपेण तावदेव इकारः आसीत् सः यकारः जातः इति न इकारः भवितुमर्हति इकारः स्यात् इति रूपेण संभावना मात्रेण परिणामः एव तत्र प्रसङ्गशब्देन अतः प्रसङ्गवाची स्थानशब्दः न तु निवृत्तिवाची इति कैयटः अत्र लिखति अतः सन्त एव प्रयोगाय नित्याः शब्दाः बुद्ध्युन्मज्जन निमज्जनद्वारेण प्रतिपाद्यन्ते ते शुद्ध्युपास्यः इत्यपि प्रयोगः अस्ति सुधी उपास्य इति अपरः अस्ति सुधिभिः उपास्यः इति अपि अस्ति सुधिभिः उपास्यः इत्यत्र सुब्लुकृते समासे जाते सुधी उपास्य इत्यवस्थायां यण् भवति इत्येतत् सर्वं बुद्धिविपरिणामः एव अत्र किमपि नास्ति व्यत्यासः न भवति सुधिभिः उपास्य इत्यत्र भिस् गत्वा तत्र ई इति केवलम् अवशिष्यते इकारस्य स्थाने यकारः भवति इत्येतत् किमपि नास्ति एतत् सर्वम् अस्माभिः केवलं बुद्धिवैषद्याय उच्यते तस्मात् यदि आदेशाः स्वीक्रियन्ते तर्हि शब्दनित्यत्वहानिरूपदोषः नास्ति इति यदि उच्यते तर्हि मया अपि तदेव क्रियते आगमविषयेपि मया तदेव क्रियते किं क्रियते बुद्धिपरिणाम एव क्रियते आदेशास्तर्हि इमे भविष्यन्ति भोः आगमः इत्युक्ते कीदृशः भवति अयमपि एकः आदेशः कथम आदेशः भवति अनागमकानां सागमकाः तर्हि तत्र सुधातोः तृ इति प्रत्ययः अस्ति तृ इति अनिट् प्रत्ययः इदानीम् अनिट् तृ प्रसंगे सेट् तृ क्रियते अर्थात् तृ प्रसंगे इतृ क्रियते इतृ इडागम विशिष्टः तृ इत्यायाति इत्यर्थः तर्हि अत्र किं कृतं बुद्धिपरिणामः एव कृतः तत्र कोऽपि व्यत्यासः न जातः सु तृ इति अस्त्यैव तत् पृथक् सु इतृ इत्यपि अपरमस्त्यैव गुणानन्तरं सो इतृ तदपि एकमस्त्यैव सावु इतृ तदपि अस्ति
सवितृ इत्यपि एकमस्ति, सविता इत्यपि अपरः शब्दः अस्ति। एकस्य शब्दस्य विपरिणामेन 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 सविता इति रूपं न भवति। सुधातोः तृ इति प्रत्ययः इति एकं तद् भिन्नमेव रूपं, सविता इति अपरमेव भिन्नं रूपम्, उभयमपि सिद्धमेव अस्ति, साध्यं किमपि नास्ति। परन्तु किमर्थं साध्यते, प्रक्रिया किमर्थमुच्यते, कथं सविता इति जातमिति ज्ञातव्यं खलु, तदर्थं प्रक्रिया उच्यते। तर्हि किं क्रियते, अनिट् बुद्धिप्रसङ्गे सेड् बुद्धिः क्रियते। अनिट् बुद्धिः इत्युक्ते इड् रहित बुद्धिः, इड् रहित बुद्धिप्रसङ्गे सेड् बुद्धिः इट् सहित बुद्धिः क्रियते, अर्थात् त्रिवृद्धिप्रसङ्गे इतृबुद्धिः क्रियते इत्यर्थः। एवमेव अन्यत्रापि आगमेषु द्रष्टव्यम्। एवञ्च किं जातम्, अनिट् बुद्धि प्रसंगे सेड् बुद्धि क्रियते इति सिद्धम्। तस्मात् बुद्धिविपरिणाम एव बुद्धिकृतः स्थान्यादेशभावः एव अत्रापि स्वीक्रियते। तस्मात् शब्दनित्यत्वहानिर्नास्ति इत्युक्तम्। अतः कथं तत् कथम् इति पृष्टे तत्र भाष्यकाराः वदन्ति, सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारेऽपि नित्यत्वं नोपपद्यते। अतः सर्वे सर्वपदादेशाः पदशब्देन सुप्तिगन्तं गृह्यते, न सुप्तिगन्तं गृह्यते, अपि तु कार्यप्रतिपाद्यमात्रं प्रतिपद्यमानं प्रतीयमानं प्रकृतिप्रत्ययादि तत्सर्वं पदम्। अतः इदानीं तृ इत्यपि एकं पदं, तस्य स्थाने इतृ इति अपरस्य पदस्य प्रयोगः क्रियते। अतः सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारेऽपि, यदि कश्चन शब्दः नित्यः एक अपिबत् इति कश्चन शब्दः अस्ति, तत्र कुत्रचित् तकारस्य लोपः भवति, अपिब इति भवति चेत् तदानीं नित्यत्वं नोपपद्यते। अतः किं क्रियते, अस्माभिः सर्वे सर्वपदादेशाः इति रूपेण बुद्धिविपरिणाम एव स्वीक्रियते। तस्मात् शब्दनित्यत्वविषये न कापि क्षतिः इति। अत्र उद्योतप्रदीपाभ्यां किञ्च अतिशयितः विषयः चर्चितः अस्ति, सति समये तान् विषयान् पश्यन्तु। इतः परं सन्निपातन्यायाधिकरणम् इति अपरमधिकरणम् आरभ्यते। तदधिकरणम् अग्रिमकक्षायां वक्ष्यामि।